भविष्यपुराणम् उत्तरपर्व 93तमोऽध्यायः। आग्नेयी चतुर्दशी व्रत माहात्म्यवर्णनम्। श्रीकृष्ण उवाच। चतुर्दशी महाराज हुत भुग्दयिता शुभा नष्टस्तदा हव्यवाहः पुनरस्तित्वमाप्तवान्। युधिष्ठिर उवाच। कथमग्नि पुराणष्टो देवकार्येऽप्युपस्थितः केनाग्नित्वं कृतं तत्र कथं हि विदितो नलः। एतद्वदस्व देवेश सर्वं हि विदितं तव। श्रीकृष्ण उवाच। पुरासुरा महाराज तारकेण पराजिताः अपृच्छन् विश्वकर्तारं तारकं को वधिष्यति। उवाचासो चिरं ध्यात्वा रुद्रो मा शुक्रसम्भवः गङ्गास्वाहाग्नितेजोजः शिशुर्दैत्यं वधिष्यति। एवं श्रुत्वा गता देवा यत्र शम्भो सहोमया प्रणम्यते तमोचुर्हि यदुक्तं ब्रह्मणा तदा। प्रतिपन्नं च रुद्रेण ओमया सहितेन तत् प्रयत्नम् अकरोत्तं च य उक्तोऽमरसत्तमैः। दिव्यं वर्षशतं साग्रं गतः कालोत्तमैथुने न चाप्युपरमस्तत्र तयोरासीत् कथञ्चन। भयं च सुमहत्तेषां देवानां समजायत। स रुद्रसम्भवो यो वै भविष्यति महाबलः स दैत्यान् दानवगणान् वधिष्यति न संशयः। केन कालेन भवति रतेर्विरतिरेतयोः एतद्विचिन्त्य प्रहितो देवैस्तत्राणेनालनौ। एतद्विचिन्त्य प्रहितो देवैस्तत्राणिलानलौ। गतौ तौ च मया दृष्टौ समस्तो विषमस्ततः शशाप च वृषदिवि देवान् गर्भविवर्जिता। यस्मात्तैर्जनितो विघ्नो मे पत्यार्थे दिवौकसं तस्मात्ते स्वेषु दारेषु जनयिष्यन्ति न प्रजाः। अथोवाच तदा देवो देवान् सर्वगणाञ्चनैः अग्निर्गृह्णातु वीर्यं मे सम्भृतं सुचिरं हि यत्। एवमुक्तोत्तरुद्रेण नष्टोऽग्निर्देवसङ्कुलात् न स्वस्थो न भुविस्थो वा न सूर्यस्थो न भूतले। देवा अन्वेषणे यत्नम् अकुर्वन्नग्निदर्शने कृमिकीटपतङ्गाश्च अष्टौ च त्रिदिवौकसः। हंसा केकाशुकवह्निः शीघ्रं शरवणं गताः शशापाग्निर्गजजिह्वा द्विगुणो वा भविष्यति। दृष्ट्वाथ विबोधा सर्वे पक्षिणं पक्षिणाम्बरं जीवं जीवकनामानं भो भो सत्यं वदस्व नः। कच्चिद्दृष्टस्त्वया वह्नेर्वनेऽस्मिन्नटता सदा न भद्रं नापि भद्रं वा
किञ्चिदेव वचो ब्रवीत् भूयो भूयस्तु पृष्टोऽपि न गामुच्चारयेच्चिरम् तुष्टस्तस्य ब्रवीद्वह्नेर्जीवं जीव वदामि ते यस्मान्न किञ्चिद् उक्तं ते तस्माच्चित्रतनोरुहाः जीव जीव पुनर्जीव यावदिच्छा तथायुषः द्वितीयं ते वरं दद्मो जीव जीवकशोभनम् व्यक्तते मानुषी वाचा स्पष्टार्था च भविष्यति कश्चिद् यदि तवाधस्थाद्भुतस्नानं करिष्यति वन्द्या वा षोडशाब्दीय क्षणाद् बालो भविष्यति मासं यश्च तृतीयं वै भक्षयिष्यत्यनिन्दितम् अजरसोमरश्चैव सर्वकालं भविष्यति इदं दत्त्वा वरांस्तस्य वह्नित्वम् अथ आप्तवान् विबोधा अपि तत्रैव तमदृश्यन्त वंशगम् ओष्मया जातकल्माषं ज्ञात्वा संहृष्टमानसः तुष्टवंशमथोच्चुस्ते देवास्त्रिभुवनेश्वराः ऊष्मया कल्मषीभूय ह्यग्निर्गर्भं धरिष्यति यो गृही वैष्णवीं यष्ठिं ब्रह्मचारी च नैष्ठिकः पण्डाग्निपालने पुण्यं यदृष्टं ब्रह्मवादिभिः वदन्तं कल्मषीयष्टे स्तं प्राप्नोति द्विजोत्तमम् वदन्तं कल्मषीयष्टे स्तं प्राप्नोति द्विजोत्तमम् वंशस्यानुग्रहं कृत्वा देव्याहृतिमथ ब्रुवन् गृह्णीत शुक्रं भद्रस्य तव पुत्रो भविष्यति युधिष्ठिरोवाच यदाग्नेर्नष्टो देवानां केनाग्नित्वं तदा कृतं भूयोऽपि केन कालेन अग्निरग्नित्वमाप्तवान् कृष्णोवाच शृणु राजन् प्रनष्टेऽग्नौ येनाग्नित्वं कदाचन यस्मिन् काले तिथीयस्य पुनरग्नित्वमाप्तवान् अतत्याग्नेरसो पूर्वमासीद्व्यतिकरो महान् अहं विद्यातपोभ्यां वै तव ज्यायान् श्रुतेन च उथत्येनैव मुक्तस्तु अंगिरा प्राह तं मुनिं गच्छावो ब्रह्मसदनं मरीचि प्रमुखैर्द्विजैः उपेतं चान्यमुनिभिर्ब्रह्मराजर्षि सत्तमैः उत्थत्य प्राह सद्ब्रह्मन् ऋषींस्तान् स्तब्धमानसः जायान् वा कथमोऽस्माकम् इति न कथ्यतां स्फुटम् अथोवाच मुनिर्ब्रह्मा तावुभौ क्रुद्धमानस आनयध्वं द्रुतं गत्वा विबोधान् भुवनेश्वरान् ततो विवादं पश्यामि भवतां तैः समेत्य च ततस्तौ सहितौ नत्वा नित्यतुश्च ऋषींस्तदा ततस्तौ सहितौ नत्वा निन्यतुश्च ऋषींस्तदा लोकपालान् महेन्द्रादीन् संयमान् वरुणानिलान्
साध्यान् मरुद्गणान् विश्वान् ऋषीन् भृग्वग्निनारदान् गन्धर्वान् वित्तरक्षोघ्नान् राक्षसान् दैत्यदानवान् नायातस्तत्र तिग्मांशुः सर्वे चान्ये समागताः। दृष्ट्वा तु विबोधान् सर्वान् ब्रह्मा प्रोवाच तान् ऋषीन् आनयध्वमितः सूर्यं साम्ना दण्डेन वा पुनः एवमुक्तो गतस्तावत् उत्थत्य सूर्यमण्डलम् स गत्वा प्राहमार्तण्डं शीघ्रमेह्येव संविदम् स उत्तत्यम् अथोवाच कथं ब्रह्मन् व्रजाम्यहम् एवमुक्त्वा गतः सूर्यो भुवने मयि निर्गते एवमुक्तो मुनिप्रायात् सर्वदेव समागमम् आचचक्षे च यत्प्रोक्तं भास्वता तपनं प्रति उवाचाङ्गिरसम्ब्रह्मा शीघ्रमेनं त्वमाणय स ततोक्त गतस्तत्र यत्रासौ तपते रविः ये हि भगवन् सूर्य तप्यते भवतान्वहम् एवमुक्तो गतः सूर्यो यत्र देवा समागताः स्थित्वा मुहूर्तं प्रोवाच किं वा कार्यमुपस्थितं पृच्छन्तमेव मार्तण्डं ब्रह्मा प्रोवाच सादरम् गच्छ शीघ्रं न दहते भुवनं यावदङ्गिराः लब्धप्रायं तु गोलोकं वर्तते कृष्णपिङ्गलम् पाटलो हरितशोणः श्वेतो वर्णप्रणाशितः शाकद्वीपं कुशद्वीपं क्रौञ्चद्वीपं सपन्नगम् दग्धमङ्गिरसा सर्वं भूयोऽपि प्रदहिष्यति यावच्च दहते सर्वं भुवनं तपसाङ्गिराः गच्छतावत् इतः शीघ्रं स्वस्थाने तपभास्कर एवमुक्तः स विभुना स्वस्थानम् अधिरूढवान् विसृष्टवान् अंगिरसं सकाशम् अमृताशिनाम् गत्वाङ्गिरा उवाचेदं गतः किं करवाण्यहम् देव अंगिरसं प्राहोस्तपोराशिम् अकल्मषम् सम्प्रशस्योच्चोरग्नित्वं कुरुत्तावन्महीतले पूर्वं यथाग्नि कृतवांस्तथा त्वमपि सत्तम यावदग्निं प्रपश्यामः क्वासौ नष्टः क्व तिष्ठति एवमुक्तः स देवैस्तो अग्नित्वं कृतवांस्तदा देवैर्दृष्टो यथा ह्यग्नेस्तत्ते सर्वं निवेदितं देवकार्ये कृते तस्मिन् देवावह्निमथा ब्रुवन् अग्नेऽग्नित्वं कुरुष्वत्वं अङ्गिरास्तु यथा पुरा एवमुक्तः सुरैर्वह्नेश्चिन्तयामास दुःखितः को मे पहृतं तेजः केनाग्नित्वं कृतं त्विह दृष्ट्वा ताग्निरङ्गिरसं तेजोराशिम् अकल्मषम् उवाच मुञ्च मत्स्थानं वचस्तोषकरं शृणु अहं ते तनयश्रेष्ठो भविष्ये प्रथमे शुभे बृहस्पतीति नामा वै तथान्ये बहवः सुताः एवमुक्त
ततो मुनिस्तुष्टो बहूंश्च जनयत्सुतान् वह्निं सञ्जनयामास पुत्रान् पौत्रांस्तदाङ्गिराः अवाप पुनरग्नित्वम् अग्निस्तस्यां तिथो नृप सर्वमेव चतुर्दश्यां सञ्जातं हव्यवाहनं हव्यवाहनदेवानां भूतानां गुह्यचारितम् ततोऽष्टपतिपत्वे च रुद्रेण प्रतिपादितम् पूजितेयं तिथिर्देवैर्दिविस्थैश्च नृपैरपि पैलजाबालिमन्वाद्यैरन्यैश्च नहुषादिभिः विषशस्त्रहतानां च सङ्ग्रामेऽन्यत्र ते क्वचित् अज्ञाता वृषपापैश्च व्यालैर्ये व्याप्य हिंसिताः नदीप्रवाहपतितः समुद्रे पर्वते ध्वनि पतितपर्वतेभ्यश्च तोयाग्निदहने मृताः उदध्यापतिता ये च एके चात्महनो जनाः तेषां शस्तं चतुर्दश्यां श्राद्धं स्वर्गसुखप्रदम् श्राद्धानि चैव दत्तानि दानानि सुलघून्यपि प्रसूनफलभोज्यानि उपतिष्ठन्ति तान्नरान् एवं तिथिरियं राजन्नाग्नेयी प्रोच्यते जनैः रौद्रीं च केचिद् इत्याहुः रुद्रोऽग्निः स च पठ्यते यस्य मनोरथं यं यं समुद्दिश्य ह्युपोषते ददाति तस्य तद्वह्निः साग्रे संवत्सरे गते चतुर्दश्यां निराहारः समभ्यर्च्य त्रिलोचनं पुष्पधूपादिनैवेद्यैरात्रौ जागरणान्नरः पञ्चगव्यं निशिप्राश्य स्वप्याद् भूमौ विमत्सरः श्यामाकमथवा भुक्त्वा तैलक्षारविवर्जितं होमकृष्णतिलैकार्यः शतमष्टोत्तरं नृप अग्नये हव्यवाहनाय सोमायाङ्गिरसे नमः ततः प्रभाते विमले स्नाप्य पञ्चामृतैः शिवम् पूजयित्वा विधानेन होमं कृत्वा तथैव च उदीरयेन्मन्त्रमेतं कृत्वा शिरसि चाञ्जलिं नमस्त्रिमूर्तये तुभ्यं नमः सूर्याग्निरूपिणे पुत्रान् यच्च सुखं यच्च मोक्षं यच्च नमोऽस्तु ते नीराजनं ततः कृत्वा पञ्चाद्भुञ्जीत वाग्यतः एवं संवत्सरस्यान्ते कृत्वा सर्वं यथोदितम् सौवर्णं कारयेद्देवं त्रिनेत्रं शूलपाणिनम् वृषस्कन्धगतं सौम्यं सितवस्त्रयुगान्वितं चन्दनेनानुलिप्ताङ्गं सितमाल्योपशोभितं स्थापयित्वा ताम्रपात्रे ब्राह्मणाय निवेदयेत् सर्वकालिकमेतत्ते कथितं व्रतमुत्तमम् संवत्सरं समाप्तं हि व्रतस्य तो यदा भवेत् काले गते बहुतिथे तीर्थस्य शरणं भवेत् मृतस्य देहो दिव्यस्थो दिव्यालङ्कारभूषितः
दिव्यनारी गणवृतो विमानवरमास्थितः देवदेवैः समशम्भोः क्रीडति त्रिपुरे चिरम् इह च गत्य कालान्ते जातः स च नृपो भवेत् तत् यज्ञधनी दक्ष ब्राह्मणो ब्राह्मणप्रियः श्रीमान् वाग्मीकृति धीमान् पुत्रपौत्र समन्वितः पत्नीगणः सम्रायुक्तश्चिरं भद्राणि पश्यति ए दुर्लभा भुवि सुरोरगमाणबाणां कामा ह्यणुत्तमगुणेन युता सदैव तानाप्नुवन्ति सितभूततिथौ सुरेशं सम्पूज्य सोमतिलकं विधिवन्मनुष्याः सम्पूज्य सोमतिलकं विधिवन्मनुष्याः इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे आग्नेयी चतुर्दशी व्रतवर्णनं नाम 93तमोऽध्यायः।